पालयसि धर्मं धर्मं पालयसि यं पालयसि धर्मं पालयसि धर्मं धर्मं पालयसि पालयसि धर्मं त्वं त्वं धर्मं पालयसि पालयसि धर्मं त्वं धर्मं त्वं त्वं धर्मं धर्मं त्वं धृत्या धृत्या त्वं धर्मं धर्मं त्वं धृत्या धृत्या त्वं त्वं धृत्या च धृत्या त्वं त्वं धृत्या च धृत्या च नियमेन नियमेन च धृत्या च नियमेन च नियमेन नियमेन च नियमेन च नियमेन च नियमेन च नियमेन च धनं वशं बहुत्र लाभं संवत्सरं दीर्घायो Okay, sir. Thank you. पालयसि धर्मं धर्मं पालयसि यं पालयसि धर्मं पालयसि धर्मं धर्मं पालयसि पालयसि धर्मं त्वं त्वं धर्मं पालयसि पालयसि धर्मं त्वं धर्मं त्वं त्वं धर्मं धर्मं त्वं धृत्या धृत्या त्वं धर्मं धर्मं त्वं धृत्या त्वं धृत्या त्वं त्वं धृत्या च धृत्या त्वं त्वं धृत्या च धृत्या च नियमेन नियमेन च धृत्या च नियमेन च नियमेन नियमेन च नियमेन च नियमेन च नियमेन च नियमेन च धनं वशं बहुत्र लाभं संवत्सरं दीर्घायो Okay, sir. Thank you. Babu.